श्री सूर्य अष्टोत्तर शतनाम स्तोत्रम्। अरुणाय शरण्याय करुणारससिंहवे असमानबलायार्थरक्षकाय नमो नमः। आदित्यायादिभूताय अखिलागमवेदिने अच्युतायाखिलज्ञाय अनन्ताय नमो नमः। इनाय विश्वरूपाय युज्यायेन्द्राय भानवे इन्दिरामन्दिराप्ताय वन्दनीयाय ते नमः। ईशाय सुप्रसन्नाय सुशीलाय सुवर्चसे वसुप्रदाय वसवे वासुदेवाय ते नमः। उज्ज्वलायोग्यरूपाय ऊर्ध्वगाय विवस्वते उद्यत्किरणजालाय ऋषिकेशाय ते नमः। ऊर्जस्वलाय वीराय निर्जयाय जयाय च ऊरुद्वया भावरूपयुक्तसारभये नमः। ऋषिवन्द्याय ऋग्घन्त्रे वृक्षचक्रजराय च ऋजुस्वभावचित्ताय नित्यस्तुत्याय ते नमः। रूपारमातृकावर्णरूपायोज्ज्वलतेजसे वृक्षाधिनाथमित्राय पुष्कराक्षाय ते नमः। लुप्तदन्ताय शान्ताय कान्तिदाय घनाय च कनकनकभूषाय खद्योताय नमो नमः। लूलिताखिलदैत्याय सत्यानन्दस्वरूपिणे अपवर्गप्रदायार्थशरण्याय नमो नमः। एकाकिने भगवते सृष्टिस्थित्यन्तकारिणे गुणात्मने घृणिधृते बृहते ब्रह्मणे नमः। ऐश्वर्यदाय शर्वाय हरिरस्वाय शौरये दशदिक्सम्प्रकाशाय भक्तवश्याय ते नमः। ओजस्कराय जयिने जगदानन्दहेतवे जन्ममृत्युजराव्याधिवर्जिताय नमो नमः। औन्नत्यपदसञ्चाररथस्थायात्मरूपिणे कमनीयकरायाब्जवल्लभाय नमो नमः। अन्तर्बहिःप्रकाशाय अचिन्त्यायात्मरूपिणे अच्युताय सुरेशाय परस्मै ज्योतिषे नमः। अहस्कराय रवये हरये परमात्मने तरुणाय वरेण्याय ग्रहाणाम् पतये नमः। ॐ नमो भास्करायादिमध्यान्तरहिताय च सौख्यप्रदाय सकलजगताम् पतये नमः। नमः सूर्याय कवये नमो नारायणाय च नमो नमः परेशाय तेजोरूपाय ते नमः। ॐ श्रीं हिरण्यगर्भाय ॐ ह्रीं सम्पत्कराय च ॐ ऐं इष्टार्थदायास्तु प्रसन्नाय नमो नमः। श्रीमते श्रेयसे भक्तकोटिसौख्यप्रदायिने निखिलागमवेद्याय नित्यानन्दाय ते नमः। श्री सूर्य अष्टोत्तर शतनाम स्तोत्रम्। अरुणाय शरण्याय करुणारससिंहवे असमानबलायार्थरक्षकाय नमो नमः। आदित्यायादिभूताय अखिलागमवेदिने अच्युतायाखिलज्ञाय अनन्ताय नमो नमः। इनाय विश्वरूपाय युज्यायेन्द्राय भानवे इन्दिरामन्दिराप्ताय वन्दनीयाय ते नमः। ईशाय सुप्रसन्नाय सुशीलाय सुवर्चसे वसुप्रदाय वसवे वासुदेवाय ते नमः। उज्ज्वलायोग्यरूपाय ऊर्ध्वगाय विवस्वते उद्यत्किरणजालाय ऋषिकेशाय ते नमः। ऊर्जस्वलाय वीराय निर्जयाय जयाय च ऊरुद्वया भावरूपयुक्तसारभये नमः। ऋषिवन्द्याय ऋग्घन्त्रे वृक्षचक्रजराय च ऋजुस्वभावचित्ताय नित्यस्तुत्याय ते नमः। रूपारमाकृतावर्णरूपायोज्ज्वलतेजसे वृक्षाधिनाथमित्राय पुष्कराक्षाय ते नमः। लुप्तदन्ताय शान्ताय कान्तिदाय घनाय च कनत्कनकभूषाय खद्योताय नमो नमः। लूलिताखिलदैत्याय सत्यानन्दस्वरूपिणे अपवर्गप्रदायार्थशरण्याय नमो नमः। एकाकिने भगवते सृष्टिस्थित्यन्तकारिणे गुणात्मने घृणिभृते बृहते ब्रह्मणे नमः। ऐश्वर्यदाय शर्वाय हरिदस्वाय शौरये दशदिक्सम्प्रकाशाय भक्तवश्याय ते नमः। ओजस्कराय जयिने जगदानन्दहेतवे जन्ममृत्युजराव्याधिवर्जिताय नमो नमः। औन्नत्यपदसञ्चाररथस्थायात्मरूपिणे कमनीयकरायाब्जवल्लभाय नमो नमः। अन्तर्बहिःप्रकाशाय अचिन्त्यायात्मरूपिणे अच्युताय सुरेशाय परस्मै ज्योतिषे नमः। अहस्कराय रवये हरये परमात्मने तरुणाय वरेण्याय ग्रहाणाम् पतये नमः। ॐ नमो भास्करायादिमध्यान्तरहिताय च सौख्यप्रदाय सकलजगताम् पतये नमः। नमः सूर्याय कवये नमो नारायणाय च नमो नमः परेशाय तेजोरूपाय ते नमः। ॐ श्रीं हिरण्यगर्भाय ॐ ह्रीं सम्पत्कराय च ॐ ऐं इष्टार्थदायास्तु प्रसन्नाय नमो नमः। श्रीमते श्रेयसे भक्तकोटिसौख्यप्रदायिने निखिलागमवेद्याय नित्यानन्दाय ते नमः। श्री सूर्य अष्टोत्तरशतनामस्तोत्रम्। अरुणाय शरण्याय करुणारससिन्धवे असमानबलायार्थरक्षकाय नमो नमः। आदित्यायादिभूताय अखिलागमवेदिने अच्युतायाखिलज्ञाय अनन्ताय नमो नमः। इनाय विश्वरूपाय विद्यायेन्द्राय भानवे इन्दिरामन्दिराप्ताय वन्दनीयाय ते नमः। ईशाय सुप्रसन्नाय सुशीलाय सुवर्चसे वसुप्रदाय वसवे वासुदेवाय ते नमः। उज्ज्वलायोग्यरूपाय ऊर्ध्वगाय विवस्वते उद्यत्किरणजालाय ऋषिकेशाय ते नमः। ऊर्जस्वलाय वीराय नित्ययाय जयाय च।